గణేష నవరాత్రి ఉత్సవాలను పురస్కరించుకుని ఆధ్యాత్మిక కార్యక్రమాలు కొనసాగుతున్నాయి. జైనత్ మండలంలోని రాంపూర్టి గ్రామంలో బాజా భజంత్రీల నడుమ ఉత్సవ విగ్రహాన్ని ఊరేగించారు. వేద పండితుల వేద మంత్రాల నడుమ 108 కలశాలతో శాస్త్రోక్తంగా పూజాధికారాలు చేపట్టారు. స్వామివారికి పంచామ్రాలతో అభిషేకించి భక్తి ప్రపత్తులు చాటుకున్నారు. ఎంతో వైభవంగా కన్నుల పండుగ కార్యక్రమం కొనసాగుతుంది. ఇక భక్తులు హాజరై స్వామివారి కృపకు పాత్రులయ్యారు. ప్రత్యేక పూజా కార్యక్రమాలతో గ్రామంలో భక్తిభావం వెల్లివెలిసింది. ब्रह्मणे नमस्ते वायो अत्तङ्कर्णे विस्तृणयाम देवाः सूर्यस्य रश्मिभिः श्रेष्ठाय नमो श्रेष्ठाय नमो अत्तङ्कर्णे विस्तृणे इति गन्धः। ॐ श्रियाणीर्याय श्रियं वयोजनकृभ्यो ददातु। सुमङ्गलेर्यं मदोरिमागं तस्य प्रकृतिरेण आमोहृष्टामया भवन्ति स्थूलमक्तां सत्यं देवं जगत्कारणमच्युतं अनस्वेदारं अवधातारो अवदातो सर्वतो मां पाहि पाहि समक्तातो विज्ञानमयोसे सर्वं ब्रह्मादि कन्यामय विज्ञानमयोसे सर्वं जगदिदं सर्वं जगं वै प्रत्येते अम्भोदिरामो नलो निवरः पञ्चत्वादिवाक् प्रजतप्रधाने ब्रह्मक्रियाधीनः।